श्रीषोडशबाहुनृसिंहाष्टकम्। भूखण्डं वारणाण्डं परवरविरटं ढम्पडम्पोरुडम्पं ढिण्डिण्डिण्डिण्डिडिम्बं दहमपि दहमैर्झम्पझम्पैश्च झम्पैः तुल्यास्तुल्यास्तु तुल्या धुमधुमधुमकैः कुङ्कुमाङ्कैः कुमाङ्कैः एतत्ते पूर्णयुक्तम् अहरह करहः पातु मां नारसिंहः। भूभृद्भूभृद्भुजङ्गं प्रलयरववरं प्रज्वलज्वालमालं खर्जर्जं खर्जदुर्जं खिखच खच खचित् खर्जदुर्जर्जयन्तं भूभागं भोगभागं गगगगगगनं गर्दमर्त्युग्रगण्डं स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां नारसिंहः। येनाभ्रङ्गर्जमानं लघु लघुमकरो भालचन्द्रार्कदंष्ट्रः हेमाम्भोजं सरोजं जट जट जटिलो झाड्यमानस्तु भीतिः दन्तानां बाधमानां खगट खगटवो भोजजानुः सुरेन्द्रः निष्प्रत्यूहं स राजा गह गह गहतः पातु मां नारसिंहः। शङ्खं चक्रं च चापं परशुमशमिषुं शूलपाशाङ्कुशास्त्रं बिभ्रन्तं वज्रखेटं हलमुसलगदा कुन्तमद्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलधनलनिभं हारकेयूरभूषं वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः। पादद्वन्द्वं धरित्री कटिविपुलतरो मेरुमध्यूढ्वमूरुं नाभिर्ब्रह्माण्डसिन्धुः हृदयमपि भवो भूतविद्वत्समेतः दुश्चक्राङ्कं स्वबाहुं कुलिशनखमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्निः सुविद्युत् सुरगणविजयः पातु मां नारसिंहः। नासाग्रं पीनगण्डं परबलमथनं बद्धकेयूरहारं रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रं गाम्भीर्यं पिङ्गलाक्षं भ्रुकुठितविमुखं षोडशार्धार्धबाहुं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः। के नृसिंहाष्टके नरवरसदृशं देवभीत्वं गृहीत्वा देवन्द्यो विप्रदण्डं प्रतिवचनपयायाम्यनप्रत्यनैषीः शापञ्चापञ्चखड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्ये दैत्यनादं प्रकच विविदुषा पातु मां नारसिंहः। झञ्झञ्झञ्झञ्झकारं झष झष झषितं जानुदेशं झकारं हुं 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 हकारं हरितकहसा यन्दिशेवं वकारं वं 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 वकारं वदनधलिततं वामपक्षं सुपक्षं लल्लल्लल्लकारं लघुवणविजयः पातु मां नारसिंहः। भूतप्रेतपिशाचयक्षगणशो देशान्तरोच्चाटनात् चोरव्याधिमहज्वरं भयहरं शत्रुक्षयं निश्चयं सन्ध्याकाले जपतमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरो वरस्तु जयिता सत्पूजितां भूतये। इति श्रीविजयेन्द्रतीर्थकृतं श्रीषोडशबाहुनृसिंहाष्टकं सम्पूर्णम्।